शरणं मम तस्मात् कारणे भवति सदा युः पुरुषः सितेन्द्रिय आयुष्येवेन्द्रिये प्रति महागणदेवता प्रसाद सिद्धिरस्तु। ओम यज्ञेन यज्ञमेदन्त देवाः ओम यज्ञेन यज्ञमेदन्त देवाः तानिधर्मणि प्रभुर्वे साध्यासन्ति देवाः महागणदेवताभ्यो यथास्थानं प्रविश्य हविशोभनार्थं सरस्वती देवतामवाहयामि स्थापयामि आपयामि पूजयामि महासर्वदेवताभ्यो भद्रादे भूषणेरद्रस्तो शुक्रग्रह देवतामवाहयामि स्थापयामि पूजयामि सम्यग्नेरग्निस्करच्छन्नस्तमद सूर्यः संवातवात्वरपश्रुतः शनैश्चरग्रह देवतामवाहयामि स्थापयामि पूजयामि कयानश्चित्रा भवति सदा वृदशका कयशिष्टावृता ओमसिनैतवर्णरश्मसुजकेवनप्रणनिरण वस्त्रार्थम् अक्षदानं समर्पयामि यज्ञोपवीतं परमनित्रमजापतेरसहजं पुरस्तात् आयुष्यमग्रेमृतं शुभं समर्पयामि। नमः ओम श्रीप्रदाय नमः ओम पद्मनलयाय नमः ओम पद्माक्षे नमः ओम पद्मपुत्राय नमः ओम शिवानुजाय नमः ओम महाविद्याय नमः ओम महापाचकनाशिन्ये नमः ओम महाश्रियाय नमः ओम महाविद्ये नमः ओम महाभोगाय नमः ओम महाभुजाय नमः ओम महाभागाय नमः ओम महोत्साहाय नमः ओम दिव्यंगाय नमः ओम सर्वजिताय नमः ओम महाकाल्ये नमः ओम विंध्यवासाय नमः ओम विंध्याचल विराजिताय नमः ओम चंडिकाय नमः ओम वैष्णव्ये नमः ब्राह्म्ये नमः ब्रह्मज्ञानैकसाधनाय रूपशोभाकिताय नमः वाग्देव्ये नमः वरारूढाय नमः वारक्ष्ये नमः वारिजासनासाय नमः चित्राम्बराय नमः कामप्रदाय नमः मंदाय नमः वंज्याय नमः विद्याधर सुपूजिताय नमः श्वेताननाय नमः नीलभुजाय नमः चतुर्वर्गफलप्रदाय नमः चतुरासनाय साम्राज्ये नमः रक्तमध्याय नमः स्वच्छन्दर्त्ये नवरिञ्चामि अमृतमस्तु अमृतमस्तुषमहन्तं आदित्यवर्णानि सर्वाणि रूपाणि विजिज्ञातीरः नामानि कृत्वा विवरमिदास्ते सम्राजिञ्च विराजिञ्च रभे श्रीर्यातनां गृहे लक्ष्मी राष्ट्रस्य मुखे दयामातकं सृजामसे आनन्दकर्पूरदेजो नीराजनं समर्पयामि नीराजनन्द्रं शुद्ध आचमनीयं समर्पयामि श्रीरस्तन्मङ्गलार्पणं नित्यश्रीरस्तु नित्यमङ्गला श्रीमन्मन्दकटाक्षलब्धिवः ब्रह्मेन्द्रगणेतां सर्वमङ्गलमाङ्गल्ये स्वे सर्वार्थसाधिके शरण्ये त्र्यम्बके देवी ओम ध्रुवं ध्रुवं देव बृहस्पति मुहूर्त सुमुहूर्तस्तु वेद सुमुहूर्तकाले सूर्यादीनां नवानां ग्रहाणां अत्यन्तानुकूल्यता फलसिद्धिरस्तु। అయ్యగారు ఒక్కసారి కొద్దిగా వెనక్కి వస్తే ఛానల్స్కి నాకు కొట్టండి మీరు కొట్టండి స్టాండ్ లేక పెట్టింగ్ చెయ్యి స్టాండే కదా ఆడికి ఒక ఫోటో క్లిక్ అయితే చాలు మనకి వీడియో